नमो नमः। अहम् अकल्पिता सप्रे। इदानीं माध्यमिकपाठ्यक्रमस्य द्वितीयभागे विद्यमानं कर्तव्यनिष्ठा इति 18तमं पाठं पाठयामि। आदौ 5,100तमे पृष्ठे दत्तानि पाठस्य उद्देश्यानि पठामः। इमं पाठं पठित्वा भवान् अथवा भवती दौवारिकस्य चरित्रचित्रणं करिष्यति। पाठस्य सारांशं कथारूपेण लेखिष्यति। कर्तव्यनिष्ठायाः महत्त्वं वर्णयिष्यति। पाठगतघटनानां क्रमेण संयोजनं करिष्यति। सन्धियुक्तपदानां सन्धिविच्छेदं करिष्यति। एतदर्थं पाठपठनसमये अहं सन्धिविच्छेदं कृत्वा एव पठामि। विशेषानुसारं वाक्येषु विशेषणस्य प्रयोगं करिष्यति। पाठपठनसमये तदा तदा विशेषणविशेष्यसम्बन्धं सूचयामि। पाठान्ते च विस्तरेण चिन्तयिष्यामः। आरम्भे पाठस्य भूमिकां वदामि। विषयसूच्यां यद्यपि अस्य पाठस्य अग्रे कथा इति लिखितम् अस्ति, तथापि एषा कथा न वर्तते, अपितु अयं पाठः शिवराजविजयः इति ग्रन्थात् सङ्कलितः एकः संवादरूपात्मकः भागः विद्यते। अम्बिकादत्तव्यासमहोदयेन शिवराजविजयः इति ऐतिहासिकग्रन्थः रचितः। अस्य मूलग्रन्थस्य मुखपृष्ठं सामान्यज्ञानार्थम् अत्र दर्शयामि। संस्कृतसाहित्ये अयं प्रथमः ऐतिहासिक उपन्यासः इति मन्यते। महाराष्ट्रसाम्राज्यस्य संस्थापकस्य शिवराजस्य चरित्रम् अत्र समुपस्थापितम्। मुगलशासनस्य समुत्पाटनपटोः शिववीरस्य नाम शिवाजीमहाराजस्य चरित्रम् अस्मिन् काव्ये 3 विरामेषु 12 निश्वासेषु च सुनिबद्धम्। इस शिवराज विजय काव्य की रचना 3 विरामों में और 12 निश्वास यानी अध्यायों में विभाजित की गई है। ये पाठ इस काव्य के द्वितीय निश्वास से है। पतन्त्यः परम्पराः, यवनानां दुराचाराः, भारतीयानां सहिष्णुताः सर्वम् अस्मिन् काव्ये वर्णितम् अस्ति। वीररसप्रधानम् एतत् काव्यम्। 1857 के प्रथम स्वाधीनता संग्राम की विफलता के बाद जनता में भय तथा आतंक फैल गया था। इस रचना के देशभक्तिपूर्ण कथानक के माध्यम से लेखक ने जनमानस के हृदय में उत्साह की भावनाओं का संचार करने का प्रयास किया है। लोभ मनुष्य को पाप के गर्त में डाल देता है। सदाचारी मनुष्य किसी भी प्रकार के लालच में न फंसते हुए अपने कर्तव्य मार्ग से नहीं हिलता। इसी भाव को प्रस्तुत पाठ में सन्यासी और दौवारिक मतलब द्वारपाल के बीच हुए संवाद से बताया है। मूलकाव्यस्य शिववीरः नायकः, परं प्रस्तुते पाठे सन्यासी तथा च दौवारिकः एतौ द्वौ एव स्तः। पाठान्ते गौरसिंहः परिवेशप्रदर्शकः अपि वर्तते। एषः पाठः नाट्यांशः प्रवर्तते। प्रवेशः एवमस्ति। सन्यासी शिवराजस्य समीपे गन्तुम् इच्छति, किन्तु सन्यासिनां मेलनसमयः पूर्वाह्णे महाराजस्य सन्ध्योपासनसमये एव निश्चितः अस्ति। अयं सन्यासी तु रात्रौ आगतः, तथा च न सः निमन्त्रितः न वा परिचयपत्रयुतः। अतः दौवारिकः
शिववीरभवनं गच्छन्तं सन्यासिनं प्रतिवारयति। तस्मै प्रवेशं न अनुमन्यते। वस्तुतः सन्यासी महाराजस्य जन एव अस्ति। दौवारिकः दौवारिकतायां योग्यः उत न इति परीक्षितुं सः नाटकम् इदं करोति। मूलपाठं पठामः। प्रथमः एकांशः। कोऽपि सन्धिविच्छेदं कृत्वा एव पठामि। कः अपि काषायवासाः समासः अस्ति। काषायं वासः यस्य असौ बहुव्रीहिः। काषाय मतलब गेरु रंग का। वासः वासस सकारान्तः नपुंसकलिंग शब्दः प्रथमा एकवचनम्। अर्थ है वस्त्र। काषाय वासाः माने गेरु वस्त्रधारी। धृततुम्बिपात्रः धृतं तुम्बिपात्रं येन सः बहुव्रीहिः। तुम्बिपात्रधारी इति अर्थः। चित्रे पश्यामः सन्यासी काषायवस्त्रं धृतवान् अस्ति। तस्य वामहस्ते यत् पात्रं दृश्यते तत् तुम्बिपात्रम्। भस्मलिप्तललाटः भस्मना लिप्तं ललाटं यस्य असौ बहुव्रीहिः। जिसने मस्तक पर भस्म धारण किया है ऐसा। रुद्राक्षमालाभूषितः रुद्राक्षाणां माला रुद्राक्षमाला षष्ठी तत्पुरुषः। रुद्राक्षमालया भूषितः सः। रुद्राक्षमालाभूषितः बहुव्रीहिः। हिंदी में अर्थ रुद्राक्ष की माला से भूषित। भव्यमूर्तिः भव्या मूर्तिः यस्य सः बहुव्रीहिः। दिव्य स्वरूप वाले। सन्यासी प्रविशति। पहले इस वाक्य का हिंदी में सरल अनुवाद बताती हूँ। गेरु वस्त्रधारी तुम्बी पात्रधारी ललाट पर भस्मलेपन किए हुए रुद्राक्ष की माला से जो शोभायमान दिख रहे हैं और दिव्य स्वरूप वाले सन्यासी ने प्रवेश किया। कितना दीर्घ वाक्य प्रयोग है नवा। यहाँ विशेष ध्यान दे। एतस्मिन् दीर्घवाक्ये काषायवासाः धृततुम्बिपात्रः भस्मलिप्तललाटः रुद्राक्षमालाभूषितः भव्यमूर्तिः एतानि सर्वाणि समस्तपदानि पुल्लिंगे प्रथमा विभक्तौ एकवचने सन्ति। अस्मिन्नेव वाक्ये सन्यासी इति पदम् अपि पुल्लिंगे प्रथमा विभक्तौ एकवचने एव अस्ति। एतानि सर्वाणि समस्तपदानि बहुव्रीहि समासस्य उदाहरणानि सन्ति। बहुव्रीहि समासः विशेषणरूपेण प्रयुज्यते। सामान्यतः अन्यपदप्रधानः बहुव्रीहिः इति उच्यते। यथा धृततुम्बिपात्रः इति उदाहरणे धृतं तुम्बिपात्रं येन सः इति विग्रहवाक्यं समस्तपदे अविद्यमानं सन्यासी इति अन्यपदं सूचयति। उपरितन सर्वाणि समस्तपदानि सन्यासी पदस्य विशेषणानि सन्ति। तथा च सन्यासी पदं विशेष्यम् अस्ति। विशेषण विशेष्य संबंध विषये अस्मिन् पाठान्ते सविस्तरं चिन्तयिष्यामः। पाठं पठामः। सन्यासी वदति, कथम् अस्मान् सन्यासिनः अपि कठोरभाषणैः तिरस्करोषि? हम जैसे सन्यासियों को कठोर वचनों से
अपमानित कैसे करते हो? ऐसा सन्यासी ने पूछा। वचनेन अनेन एतत् ज्ञायते यत् तत्कालीने समाजे सन्यासिनां विशिष्टं स्थानम् आसीत्। इत्थं कस्य अपि काव्यस्य अध्ययनसमये न केवलं तस्य अनुवादः ज्ञातव्यः, अपि तु तस्मिन् प्रयोक्तानि वचनानि, भाषाशैली, प्रसङ्गाः तत्कालीनं समाजमनः जीवनशैलीं, संस्कृतिं वा सूचयन्ति इत्यपि अवगन्तव्यम्। एतादृश अध्ययनेन अस्माकं ज्ञानं समृद्धं भवति। अग्रे पठामः। दौवारिकः वदति, भगवन्, भवान् सन्यासी, तुरीयाश्रमसेवी। तुरीयम् आश्रमं सेवितुं शीलं यस्य सः बहुव्रीहिः समासः। तुरीयं नाम चतुर्थम् इति प्रणम्यते। प्र उपसर्गेण सह नमधातोः यक् लट् लकारः प्रथमपुरुषः एकवचनम्। कर्मवाच्यमिदम्। चतुर्थ आश्रम में रहने वाले आपको यानी कि सन्यासी को प्रणाम करता हूँ। परंतु प्रभूणाम् आज्ञाम् उल्लंघ्य, उत लंघ धातुः ल्यप अव्ययम्, उल्लंघन करके इति अर्थः। प्रभूणाम् आज्ञाम् उल्लंघ्य निज परिचयम्, स्वस्य परिचयम् अददत् एव आयाति। न ददत् इति न देते हुए दा धातोः शत्रुप्रत्ययः। 12,100 पृष्ठे 112वें पन्ने पर दोषेण शतप्रत्यय इति लिखितम् अस्ति। सः मुद्रणदोषः मन्तव्यः। शत्रुप्रत्ययः इत्येव पठनीयम्। तत् वाक्यं पुनः पठामि। परन्तु प्रभूणाम् आज्ञाम् उल्लंघ्य निजपरिचयम् अदददेव आयाति इति आकृष्यते। इदमपि कर्मवाच्यम्। खुद का परिचय बिना बताए स्वामी की आज्ञा का उल्लंघन करके आ रहे हो, इसलिए क्रोध किया, ऐसा अर्थ है। अत्र तुरीयम् इति पदं वर्तते। तस्य अर्थः चतुर्थम् इति भवति। मनुष्यजीवनं चतुर्षु आश्रमेषु विभक्तम्। ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्न्यासाश्रमश्च। एतेषु अन्तिमः इत्युक्ते तुरीयः चतुर्थः सन्न्यासाश्रमः आचर्यते तेन इति सः सन्यासी। सन्यासी वदति, अद्य अवधि सन्यासिनः ब्रह्मचारिणः न किम् अपि प्रष्टव्याः। प्रच्छधातोः तव्यत् प्रत्ययान्तं पुल्लिङ्गे स्त्रीलिङ्गे च प्रथमा बहुवचनम्। यद्यपि द्वयोः समानरूपं दृश्यते, तथापि अस्मिन् वाक्ये तु पुल्लिङ्गे अस्ति। यतः सन्यासिनः इति पुल्लिङ्गप्रथमा बहुवचनं, तस्य विशेषणम् अपि पुल्लिङ्गप्रथमा बहुवचने एव भवेत्। सन्यासी या ब्रह्मचारी लोगों को कुछ भी नहीं पूछना। आत्मानम् अपरिचाययन्तः अपि न परिचाययन्तः अपरिचाययन्तः नयतत्पुरुषः प्रवेष्टव्याः। परिचय न देने पर भी इनको प्रवेश देना चाहिए। दौवारिकः वदति, सन्यासिन्, सन्यासिन् इति हलन्तपुल्लिङ्गशब्दः अस्ति। तस्य सम्बोधनस्य एकवचनं सन्यासिन् अत्र उपयुक्तम्। सन्यासिन् विरम लोट्लकारः। न वयं दौवारिकाः ब्रह्मणः अपि आज्ञां प्रतीक्षामहे।
प्रति उपसर्गेण सह ईक्षधातोः लट्लकारस्य उत्तमपुरुषस्य बहुवचनं प्रतीक्षामहे। हे सन्यासी, रुको, हम द्वारपाल ब्रह्मा की आज्ञा के लिए भी नहीं रुकते, बल्कि यह सन्यासिनां तपसः च अंतरायाणाम, अंतराय का मतलब है विघ्न, यह सन्यासिनां तपसः च अंतरायाणाम हंता, हंतृ शब्दस्य प्रथमा एकवचनं, तस्य एव महाराज शिववीरस्य आज्ञां वयं शिरसा वहामः। सन्यासियों के तपस्या के विघ्नों को दूर करने वाले महाराज शिववीर अर्थात शिवाजी महाराज की आज्ञा को सर झुकाकर मानते हैं। सन्यासी वदति, निरीक्षस्व, त्वम् अधुना दौवारिकोऽसि, दौवारिकः असि। इस पद में स्पष्ट होता है कि तुम अत्यंत कष्ट से जीवन निर्वाह करते हो। साथ ही यहाँ सन्यासी द्वारा दौवारिक की परीक्षा हेतु स्वर्ण बनाने के निमित्त पारद भस्म देने की बात राजनीति संप्रेरित है। जैसे कि शुरू में मैंने बताया, ये दौवारिक की परीक्षा कारण सन्यासी द्वारा नाटक किया जा रहा है। निरीक्षस्वत्वम अधुना दौवारिकोऽसि, प्राणान, प्राण शब्दः नित्य बहुवचने प्रयोक्तव्यः। प्राणान अगणयन, न गणयन नय तत्पुरुषः। प्राणान अगणयन जीविकां निर्वहसि, सन्यासी को प्रवेश नहीं दिया, इसलिए सन्यासी अब द्वारपाल के मन में लालच पैदा करने की कोशिश कर रहा है। वो बोलता है कि देखो, इस समय तुम द्वारपाल पद पर नियुक्त हो, प्राणों की परवाह न कर जीवन निर्वाहार्थ धन प्राप्त कर रहे हो। त्वं सहस्रम वा अयुतम वा मुद्राराशिकृताः, मुद्राः रूप्यकाणि राशिकृताः संगृहीताः कदा अपि प्राप्स्यसि इति न कथम अपि संभाव्यते। 1000 या 10,000 मुद्रा तुम्हें किसी भी प्रकार से एक साथ कभी भी नहीं मिल सकती। दौवारिकः वदति, आम अग्रे कथ्यताम्। सन्यासी, वयंच सन्यासिनः, सन्यासिन शब्दस्य प्रथमा बहुवचनं, वयंच सन्यासिनो वनेषु गिरिकन्दरेषु च विचरामः, सर्वं रसायनतत्त्वं विद्मः। विदधातोः लट्लकारः उत्तमपुरुषः बहुवचनं। योग्यता विस्तारे विदधातोः पंचलकाराणां रूपाणाम् अध्ययनं विस्तरेण करिष्यामः। वाक्य का हिंदी में अर्थ होता है, हम सन्यासी लोग जंगलों में, पहाड़ों की गुफाओं में घूमते हैं, रसायन तत्व को जानते हैं। एते सर्वत्र भ्रमन्तः सन्यासिनः भौगोलिक, सामाजिक, भौक्तिक, रासायनिक क्रियाः अवगच्छन्ति स्म, तत्वानि च जानन्ति स्म, ततः ते सिद्धपुरुषाः भवन्ति स्म। दौवारिकः, स्यात् एवं, अग्रे अग्रे, हाँ ठीक है तो। सन्यासी वदति, तद यदि त्वं मां प्रविशन्तं, प्र उपसर्गेण सह विषधातोः शत्रुप्रत्ययान्तं पुल्लिङ्गस्य द्वितीया एकवचनम्। अर्थः भवति प्रवेश करते हुए को। न प्रतिरुन्धेः, प्रति ऋधधातोः विधिलिङ्गलकारस्य मध्यमपुरुषस्य एकवचनं। तद
अधुना एव परिष्कृतं सुसाधितम् इति अर्थः। पारदभस्म ताम्रं सुवर्णे परिवर्तनक्षमं भस्म रसविशेषं तत् पारदभस्म तुभ्यं दद्याम्। यस्मै दातव्यं तत्पदस्य चतुर्थी विभक्तिः प्रयोक्तव्या। अतः तुभ्यम् इति युष्मत् सर्वनाम्नः चतुर्थी एकवचनं प्रयुक्तम्। एषा उपपदचतुर्थी। दद्यां दा धातोः विधिलिङ् लकारस्य उत्तमपुरुषः एकवचनम्। पाठे अस्मिन् पदपरिचयः अपि अपेक्षितः। अतः पठनसमये तदा तदा पदानां रूपाणि वदन्ती अस्मि। तत् यदि त्वं मां प्रविशन्तं न प्रतिरुन्धेः तद् अधुना एव परिष्कृतं पारदभस्म तुभ्यं दद्याम्। हिंदी में अर्थ बताती हूँ। तुम मुझे अभी नहीं रोकोगे तो मैं अभी तुम्हें संशोधित किया हुआ पारे का भस्म देता हूँ। सन्यासी द्वारपाल को घूस देने की कोशिश में है। अग्रिमवाक्ये यया त्वम् इति आरंभे अस्ति, परं पूर्वतनवाक्ये भस्मपदम् अस्ति। तस्य सर्वनामप्रयोगः यया स्थाने येन इति आवश्यकः, यतः भस्म इति नपुंसकलिङ्गशब्दः यया यत् सर्वनाम्नः स्त्रीलिङ्गरूपम् अत्र दोषम् आवहति। विशेषणविशेष्यसम्बन्धः। अतः येन भस्मना त्वं गुञ्जामात्रेण अपि सर्षपमात्रेण अपि इति अर्थः। रतिभर की मात्रा से ही 52 संख्याक तुला परिमितम। 52 द्विपंचाशत संख्याक 52 तोले के बराबर परिमाण में अर्थात बहुत बड़ी मात्रा में। महापरिमितम इति भावः बहुसंख्याकं वा। ताम्रं सुवर्णं विधातुं वि उपसर्गेण सह धातोः तुमुन् शक्नुयाः। सन्यासी दौवारिकं वदति तेन पारदभस्मना त्वं बहुसंख्याकं ताम्रं सुवर्णं कर्तुं सक्षमः भवेः इति। पारदभस्म ताम्रञ्च सम्मिल्य रासायनिकक्रियाभिः ताम्रं सुवर्णं भवति इति जनाः मन्यन्ते स्म। एतस्य विधिज्ञानं न कस्यापि वर्तते। सन्यासी द्वारपाल को लालच दिखा रहा है कि मैं तुम्हें पारे का भस्म देता हूँ जिससे तुम बड़ी मात्रा में तांबे का सुवर्ण बना सकते हो। एतावती प्रथमे एकांशे विना परिचयं प्रवेशं ददातु इति सन्यासी तं दौवारिकं वदति। तदर्थं तस्मै पारदभस्मनः उत्कोचलालसाम् अपि दर्शयति। कर्तव्यनिष्ठः दौवारिकः विना परिचयं प्रवेशं दातुम् उत्कोचं स्वीकरोति उत स्वकर्तव्यपालनं करोति इति द्वितीये एकांशे पठामः। सद्यः विरमामि इति शम्।